श्रीमद् वाल्मीकि रामायणं बालकाण्डं सप्तषष्टितमः सर्गः। विश्वामित्र प्रेरणया जनकेन सभायां प्रापितं धनुरारोपणमिषेण रामो बभञ्ज विश्वामित्र अनुमोदितश्च जनको विवाहमङ्गलसिद्धये दशरथमानेतुं दूतानयोध्यां प्रैषयत्। जनकस्य वच श्रुत्वा विश्वामित्रो महामुनिः धनुर्दर्शय रामाय इति होवाच पार्थिवम्। ततः स राजा जनकः सचिवान् व्याधितेशः धनुरानीयतां दिव्यं गन्धमाल्यानुलेपितं जनकेन समादिष्टा सचिवा प्राविशन् पुरम्। तद्धनुः पुरतः कृत्वा निर्जग्मुरमितौजसः नृणां शतानि पञ्चाशत् व्यायतानां महात्मनां मञ्जूषामष्टचक्रान्तां समूहुस्ते कथञ्चन। तामादाय सुमञ्जूषामायसीं यत्र तद्धनुः सुरोपमं ते जनकम् ऊचुर्नृपतिमन्त्रिणः। इदं धनुर्वरं राजन् पूजितं सर्वराजभिः मिथिलाधिपराजेन्द्र दर्शनीयं यदीच्छसि। तेषां नृपो वच श्रुत्वा कृताञ्जलिरभाषत। विश्वामित्रं महात्मानं तावुभौ रामलक्ष्मणौ इदं धनुर्वरं ब्रह्मन् जनको जनकैरभिपूजितं राजभिश्च महावीर्यैरशक्तैः पूरितुं तदा। नैतत्सुरगणाः सर्वे सासुरा न च राक्षसाः गन्धर्वयक्षप्रवरा सखिन्नरमहोरगाः क्व गतिर्मानुषाणां च धनुषोऽस्य प्रपूरणे आरोपणे समायोगे वेपने तोलने तथा। तदेतद्धनुषां श्रेष्ठम् आनीतं मुनिपुङ्गव दर्शयैतन्महाभाग अनयो राजपुत्रयोः। विश्वामित्र स रामस्तु श्रुत्वा जनकभाषितम् वत्स राम धनुः पश्य इति राघवमब्रवीत्। महर्षेर्वचनाद् रामो यत्र तिष्ठति तद्धनुः मञ्जूषां तामपावृत्य दृष्ट्वा धनुरथाब्रवीत्। इदं धनुर्वरं दिव्यं सम्पृशामिह पाणिना यत्नवांश भविष्यामि तोलने पूरणेऽपि वा। भाडयेत्यब्रवीद् राजा मुनिश्च समभाषत। लीलया स धनुर्मध्ये जग्राहवचनान् मुनेः पश्यतां नृसहस्राणां बहूनां रघुनन्दन। आरोपयत्स धर्मात्मा सलीलमिव तद्धनुः आरोपयित्वा मौर्वीं च पूरयामास तद्धनुः। तद्बभञ्ज धनुर्मध्ये नरश्रेष्ठो महायशः तस्य शब्दो महानासीन् निर्घातसमनिस्वनः। भूमिकम्पश्च सुमहान् पर्वतस्यैव दीर्यतः निपेतुश्च नरा सर्वे तेन शब्देन मोहिताः। वर्जयित्वा मुनिवरं राजानं तौ च राघवौ प्रत्याश्वस्ते जने तस्मिन् राजा विगत साध्वसः। उवाच प्राञ्जलिर्वाक्यं वाक्यज्ञो मुनिपुङ्गवं भगवन् दृष्टवीर्यो मे रामो दशरथात्मजः। अद्यद्भुतमचिन्त्यं च अत
अतर्कितमिदं मया अद्यद्भुतमचिन्त्यं च अतर्कितमिदं मया जनकानां कुले कीर्तिम् आहरिष्यति मे सुता सीता भर्तारमासाद्य रामं दशरथात्मजम् मम सत्या प्रतिज्ञा सा वीर्यशुल्केति कौशिक सीता प्राणैर्बहुमता देया रामाय मे सुता भवतोऽनुमते ब्रह्मन् शीघ्रं गच्छन्तु मन्त्रिणः मम कौशिक बध्रन्ते अयोध्यां त्वरिता रथैः राजानं प्रश्रितैर्वाक्यैरानयन्तु पुरं मम प्रदानं वीर्यशुल्काय कथयन्तु च सर्वशः मुनिगुप्तो च काकुत्स्थौ कथयन्तु नृपाय वै प्रीतियुक्तं तु राजानम् आनयन्तु सुशीघ्रगाः कौशिकस्तुततेत्याह राजा च भाष्यमन्त्रिणः अयोध्यां प्रेषयामास धर्मात्मा कृतशासनान् यथा वृत्तं समाख्यातुं मानेतुं च नृपं तथा इत्याश्रये श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे सप्तषष्टितमः सर्गः।